हनुमत् रक्षा कवचम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु बालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। ज्ञानं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्नां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्दौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनि राक्षसेन्द्रजित्। ऊरु पुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्गे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत्। सदीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्।